शिवश्लोकम्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं स्थूलं वज्रं च खड्गं परशुमवेदं दक्षिणाङ्गे वहन्तं नागं पाशं सकण्डां मरणमरुयुधं साङ्कुशं वामभागे नानालङ्कारयुक्तं पडिगमणिनिभं पार्वतीशं नमामि। नमस्ते नमस्ते महादेव शम्भो, नमस्ते नमस्ते प्रसन्नैः बन्धो, नमस्ते नमस्ते दयासार सिन्धो, नमस्ते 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 महेश। अन्यदा शरणं नास्ति तमेव शरणं मम, तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर।